प्रमा नाम का कति विधा। प्रमा नाम यथार्थानुभवः, प्रत्यक्षम् अनुमितिः उपमितिः शाब्दबोधश्चेति चतुर्विधा प्रमा प्रमितिः। करणं नाम किम्? सोदाहरणं दर्शयत। करणं नाम फल अयोग व्यवच्छिन्नं कारणं, फलस्य अयोगेन असंबंधेन व्यवच्छिन्नं रहितं कारणं करणं इत्युच्यते। फलस्य उत्पत्तौ कर्तुः साधनानां च अपेक्षणेपि यस्मिन् सति अविलंबेन अग्रिमक्षणे फलं उत्पद्यते तत् करणं इत्यभिधीयते। यथा कुठारेण उद्यमन निपातनाभ्यां दारुणः छेदने जननीये उद्यमन निपातने करणं भवति, एवं घटं प्रति कपालसंयोगः करणं, पटं प्रति तंतुसंयोगः करणं। प्रमाणं नाम किं? कतिविधं? प्रमायाः करणं प्रमाणं, प्रमीयते अनेन इति करणार्थाभिधानो हि प्रमाणशब्दः। उपलब्धिसाधनानि प्रमाणानि इति समाख्या निर्वचनसामर्थ्यात् बोद्धव्यम्। प्रत्यक्षानुमानोपमानशब्दाः चत्वारि प्रमाणानि। तदुक्तं प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानि इति न्यायसूत्रे। तत्र प्रत्यक्षस्य करणं इन्द्रियार्थसन्निकर्षः, अनुमितिकरणं परामर्शः, उपमितिकरणं परिचायकधर्मदर्शनजन्यं वाक्यार्थस्मरणं, शाब्दबोधकरणं पदजन्यपदार्थस्मृतिः। इत्थं प्रत्यक्षम् अनुमानम् उपमानं शब्दः च एतानि चत्वारि प्रमाणानि। प्रमाणसामान्यस्य लक्षणं निरूपयत। प्रमाणसामान्यस्य लक्षणं प्रमायोगव्यवच्छिन्नत्वम् इति, इन्द्रियार्थसन्निकर्षादिषु समन्वेति। तद्यता इन्द्रियार्थयोः सन्निकर्षे सति अग्रिमक्षणे प्रत्यक्षं जायते, एवं परामर्शोत्पत्तिद्वितीयक्षणे अनुमितिः जायते। सादृश्यदर्शनाधीनवाक्यार्थस्मरणोत्तरक्षणे उपमितिः जायते। पदानां श्रवणात् पदार्थानां स्मरणे सति शाब्दबोधः उदेति। प्रत्यक्षज्ञानादि तत्तत्प्रमयान् नियतः योगः इन्द्रियार्थसन्निकर्षादीनां तत्तत्साधनानां भवतीति इन्द्रियार्थसन्निकर्षादीनि चत्वारि प्रमाणानि। ईश्वरस्य प्रामाण्यं कथम्? जीवस्य प्रामाण्यं कुतो नास्ति? ईश्वरोपि प्रमाणं भवति तस्य प्रमया व्याप्तत्वात्। ईश्वरे विद्यमानं ज्ञानं प्रमात्मकं नित्यञ्च भवति। प्रत्यक्षप्रमया व्याप्तत्वात् ईश्वरः इन्द्रियार्थसन्निकर्षवत् प्रत्यक्षप्रमाणमेव। जीवात्मा तावत् प्रमाता एव भवति, न तु प्रमाणम्। यतो हि जीवात्मनि प्रमाव्याप्तत्वं नास्ति। जीवात्मनि प्रमायाः उत्पत्तावपि सा सर्वदा न तिष्ठति, कदाचिच्च भ्रमोऽपि जायते जीवेषु। ईश्वरस्तावत् प्रमाश्रयत्वात् प्रमाता,
प्रमाव्याप्तत्वात् प्रमाणञ्च भवति। ईश्वरस्य प्रामाण्यं कुत्र उक्तम्? सूत्रकृत अनुमतं ईश्वर प्रामाण्यं तथा च सूत्रं मन्त्रायुर्वेद प्रामाण्यवच्च तत्प्रामाण्यम् आप्त प्रामाण्यात् इति। अन्यत्रापि उक्तं साक्षात्कारिणि नित्ययोगिनि परद्वारानपेक्षस्थितौ भूतार्थानुभवे निविष्टनिखिलप्रस्ताविवस्तुक्रमः लेशादृष्टिनिमित्तदुष्टि विगमप्रभ्रष्टशङ्कातुषः शङ्कोन्मेषकलङ्किभिः किमपरैः तन्मे प्रमाणं शिवः इति कुसुमाञ्जलम्। स्मर्यते च एष एव हि लोकानां शिवः पन्था सनातनः यं पूर्वे चानुसन्तस्थुः यत्प्रमाणं जनार्दनः इति भागवतपुराणे। हृत्पद्ममध्ये पुरुषं प्रमाणं सत्यात्मकं सर्वजगत्स्वरूपं ध्यायामि नित्यं परमात्मसंज्ञं चिद्रूपमेकं वचसामगम्यम् इति देवी भागवतपुराणे। प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः इति विष्णुसहस्रनामस्तोत्रे। गौतममते प्रमिति प्रमातृ प्रामाण्यानां लक्षणं किम्? प्रमा यथार्थज्ञानं, प्रमाता यथार्थज्ञानाश्रयः, प्रामाण्यं यथार्थज्ञान अयोगव्यवच्छेदः इति। तदुक्तं मितिः सम्यक् परिच्छित्तिः तद्वत्ता च प्रमातृता तदयोगव्यवच्छेदः प्रामाण्यं गौतमे मते इति कुसुमाञ्जलम्। प्रमाणानां प्रमेयविषये अभिसंप्लवः उत व्यवस्था? प्रमाणानां प्रमेयविषये क्वचित् अभिसंप्लवः क्वचित् व्यवस्था इत्युभयं सम्भवति। प्रमाणानां प्रमेयविषये अभिसंप्लवः नाम कः? सोदाहरणं दर्शयत। अभिसंप्लवः नाम संकरः। संकरो नाम समानविषयकप्रमितिजनकत्वरूपं सामानाधिकरण्यम्। अभिसंप्लवः यथा अस्ति आत्मा इत्याप्तोपदेशात् आत्मा प्रतीयते। इच्छा द्वेष प्रयत्न सुख दुःख ज्ञानान्यात्मनो लिंगम् इति लिंगज्ञानेन आत्मा अनुमीयते। युञ्जानस्य योगिनः आत्ममनसोः संयोगविशेषात् आत्मा प्रत्यक्षो भवति। इत्थम् आत्मनि शब्दानुमानप्रत्यक्षप्रमाणानाम् अभिसंप्लवः। प्रमाणानां प्रमेयविषये व्यवस्था नाम का? सोदाहरणं दर्शयत। व्यवस्था नाम असंकरः। असंकरश्च असमानविषयकप्रमितिजनकत्वरूपम् असामानाधिकरण्यम्। व्यवस्था यत अग्निहोत्रं जुहुयात् स्वर्गकामः इति उपदेशात् स्वर्गः प्रतीयते। तत्र न प्रत्यक्षं नापि अनुमानम्। अत्र स्वर्गविषये शब्दः एव प्रमाणम् इति व्यवस्था। एवं ग्रहान्तस्थितस्य जनस्य मेघगर्जने श्रूयमाणे शब्दलिङ्गेन मेघानुमानम्। तत्र न प्रत्यक्षं नाप्यागमः। अत्र मेघविषये अनुमानमेव प्रमाणम् इति व्यवस्था। प्रमितिः प्रत्यक्षप्रधाना इति सोदाहरणं दर्शयत। प्रमितिः प्रत्यक्षप्रधाना।
प्रत्यक्षेण अधिगते अर्थे आकांक्षा भावात् तथा हि जिज्ञासितमर्थम् आप्तोपदेशात् प्रतिपद्यमानः लिंगदर्शनेनापि बुभुत्सते। लिंगदर्शनानुमितञ्च प्रत्यक्षतो दिदृक्षते। उपलब्धे अर्थे जिज्ञासा निवर्तते। यथा लौकिकः कश्चिद् अमुत्र अग्निः इति आप्तोपदेशात् अग्निम् प्रत्याहित प्रत्ययः तं देशं गच्छति। प्रत्यासीदन् पुनः धूमं धूमव्यापकत्वेन व्यवस्थितं वह्निं च जानाति। आसन्नतरस्तु इदानीं इन्द्रियार्थसन्निकर्षादग्निप्रत्ययं करोति तदा निराकांक्षो भवति। एषः गुणप्रधानभावश्च यत्र प्रमाणानाम् अभिसंप्लवः तत्रैव भवति। प्रमाणानाम् अर्थद्वयं किम्? सुखं दुःखनिवृत्तिश्च प्रमाणानाम् अर्थद्वयं फलद्वयम्। प्रमाणानाम् अर्थवत्वे भाष्यवचनं किम्? प्रमाणतो अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति न्यायभाष्यवचनम्। प्रमाणतो अर्थप्रतिपत्तिः इत्यस्य कोऽर्थः? प्रमाणात् इष्टसाधनताज्ञानं दुष्टसाधनताज्ञानं च जायते इत्यर्थः। प्रमाणानाम् अर्थवत्वे प्रक्रियाद्वयं निरूपयत। ज्ञाता पुरुषः प्रमाणेन कस्यचिद् वस्तुनः इष्टसाधनतां सुखहेतुत्वं उपलभ्य ज्ञात्वा तद्वस्तु अभीप्सति प्राप्तुमिच्छति। ईप्सया युक्तश्च प्रवर्तमानः पुरुषः तद्वस्तु आप्नोति। साधनस्य वस्तुनः प्राप्त्या इष्टं सुखं दुःखनिवृत्तिं प्राप्नोति। सोऽयं प्रवृत्तेः फलेन सुखेन अभिसम्बन्धः सामर्थ्यम् इत्युच्यते। प्रवृत्तिसामर्थ्येन फलप्राप्त्या प्रमाणम् अर्थवत् भवति। एषा इच्छाघटिता प्रक्रिया। ज्ञाता पुरुषः प्रमाणेन कस्यचिद्वस्तुनः दुष्टसाधनतां दुःखहेतुत्वम् उपलभ्य ज्ञात्वा तद्वस्तु जिहासति त्यक्तुमिच्छति। जिहासया युक्तश्च प्रवर्तमानः पुरुषः तद्वस्तु जहाति। दुष्टसाधनस्य वस्तुनः त्यागेन अनिष्टं दुःखं जहाति। सोऽयं प्रवृत्तेः फलेन दुःखनिवृत्त्या अभिसम्बन्धः सामर्थ्यम् इत्युच्यते। प्रवृत्तिसामर्थ्येन फलप्राप्त्या प्रमाणम् अर्थवत् भवति। एषा द्वेषघटिता प्रक्रिया। प्रमाणानाम् अर्थवत्वे इच्छाघटितां प्रक्रियां सोदाहरणं निरूपयत। अनुभवसिद्धमेतत् यत् इष्टसाधनताज्ञानात् फलेच्छातश्च उपायेच्छा जायते। ततः प्रमाता तद्विषये प्रवर्तते। तया प्रवृत्त्या उपायविषयिणी चेष्टा भवति। ततः तया चेष्टया उपायप्राप्तिः भवति। ततः इष्टप्राप्तिः भवति इति क्रमः। यथा आदौ पुष्टिसाधनं क्षीरपानम् इति ज्ञानं
जायते। तदेव इष्टसाधनता ज्ञानम् इत्युच्यते। तेन सह पुष्टिरूप फलेच्छा अपि भवति। पुष्टिः मे भवतु इति। ततः पुष्टिप्राप्तिं प्रति साधनं यत् क्षीरपानं तद्विषयिणी इच्छा भवति। क्षीरपानं मे भवतु इति। ततः सह प्रमाता क्षीरपाने प्रवृत्त्या चेष्टते। क्षीरं पीत्वा पुष्टिं प्राप्नोति इति। प्रमाणानां अर्थवत्वे द्वेषघटितप्रक्रियां सोदाहरणं दर्शयत। दुष्टसाधनताज्ञानेन फलद्वेषवशात् च उपायद्वेषः जायते। ततः निवृत्तिः भवति। निवृत्त्या उपायहानविषयिणी चेष्टा। ततः उपायहानम्। ततः अनिष्टनिवृत्तिः जायते। यथा मनुष्याणां दुःखमयः रोगः द्वेषविषयः भवति। तथा च रोगहेतुः धूमपानम् इति ज्ञानम् दुष्टसाधनताज्ञानम् इत्युच्यते। तेन सह रोगरूपफलद्वेषः यदा भवति तदा ताभ्यां धूमपानरूपोपायद्वेषः जायते। तस्मात् धूमपानरूपोपायात् निवृत्तिः प्रयत्नः जायते। ततः धूमपाननिवर्तनचेष्टा भवति। ततः धूमपानत्यागः। तेन रोगशमनं भवति इति। केषु चतुर्षु प्रमाणतत्त्वं परिसमाप्यते? प्रमाणं, प्रमाता, प्रमेयं, प्रमितिः इत्येषु चतुर्षु प्रमाणतत्त्वं परिसमाप्यते। प्रमाता यस्य ईप्सा जिहासा युक्तस्य प्रवृत्तिः सः प्रमाता। प्रमाणं प्रमाता येन साधनेन अर्थं प्रमिणोति तत् प्रमाणं। प्रमेयं योऽर्थः प्रमीयते तत् प्रमेयं। प्रमितिः यद् अर्थविज्ञानं सा प्रमितिः। प्रमिति प्रमातृ प्रमेय प्रमाणेषु चतुर्षु कार्यकारणविभागं साधारण असाधारणभेदञ्च दर्शयत। प्रमितिः कार्यं फलं, प्रमातृ प्रमेय प्रमाणानि कारणानि, प्रमाता प्रमेयश्च साधारणकारणे भवतः। प्रमाणम् असाधारणं कारणं करणं भवति। असाधारणत्वञ्च संयोगवत् चरमभाविता। प्रमाता प्रमेयश्च प्रमितीनां साधारणकारणमेव न तु असाधारणकारणं कुतः। प्रत्यक्षम् अनुमितिः उपमितिः शाब्दबोधश्चेति चतस्रः प्रमितयः। एकस्यैव प्रमातुः पुरुषस्य प्रत्यक्षादि चतुर्विधप्रमितयः सम्भवन्ति इत्यतः प्रमाता प्रत्यक्षादि प्रमितीनां साधारणकारणं भवति। असाधारणकारणं न भवति। नापि प्रमेयं प्रत्यक्षादि प्रमितीनां असाधारणकारणं भवितुमर्हति। यतः एकविधप्रमेयविषयिण्यः चतस्रः अपि प्रमितयः भवितुम् अर्हन्ति। यथा अयमग्निः इति अग्निविषयकप्रत्यक्षम्, पर्वतो वह्निमान् इति अग्निविषयकानुमितिः, महानसे वह्निरस्ति इति आप्तोपदेशात् वह्निविषयकशाब्दबोधः इति।
प्रमाणानि प्रत्यक्षादि प्रमितीनां असाधारण कारणान्येव न तु साधारण कारणानि कुतः। प्रमाणानि चतसृषु प्रमितिषु असाधारण कारणानि भवन्ति। यत्र इन्द्रियार्थसन्निकर्षः वर्तते तत्र प्रत्यक्षाख्या प्रमितिः एव जायते। यत्र परामर्शः वर्तते तत्र अनुमित्याख्या प्रमितिः एव। यत्र अतिदेशवाक्यार्थस्मरणं वर्तते तत्र उपमित्याख्या प्रमितिः एव। यत्र पदजन्यपदार्थोपस्थितिः वर्तते तत्र शाब्दबोधाख्या प्रमितिः एव जायते। तस्मात् प्रत्यक्षादि प्रमितिषु इन्द्रियार्थसन्निकर्षादीनि चत्वारि असाधारणकारणानि एव न तु साधारणकारणानि। प्रमितीनां प्रत्यक्षानुमित्यादिभेदेन भिन्नव्यपदेशं प्रति किं कारणम्? प्रमितीनां प्रत्यक्षानुमित्यादिभेदेन भिन्नव्यपदेशं प्रति प्रमाणं कारणम्। प्रमाणानि चतसृषु प्रमितिषु असाधारणानि इति भिन्नव्यपदेशकारणानि भवन्ति। व्यपदेशभेदे प्रमाता प्रमेयश्च कारणं भवितुं नार्हति, यतः प्रमाता प्रमेयश्च चतसृषु अपि प्रमितिषु साधारणः भवति। कर्तृकरणयोः कुत्र चरितार्थता? सोदाहरणं दर्शयत। कर्ता करणे चरितार्थः भवति न तु फले। यथा पुरुषः परशुव्यापारे चरितार्थः भवति न तु दारुद्वैधीभावे। दारुद्वैधीभावाय उद्यतः पुरुषः न दारुद्वैधीभावे साक्षात् व्याप्रीयते, अपि तु परशोः उद्यमननिपातनस्वरूपव्यापारे एव व्याप्रीयते। पुरुषः यागानुष्ठाने चरितार्थः भवति न तु स्वर्गे चरितार्थः। स्वर्गकामः पुरुषः न साक्षात् स्वर्गे व्याप्रीयते, किन्तु तत्करणे यागानुष्ठाने एव। यागव्यापारात् अपूर्वादेव स्वर्गः उत्पद्यते। प्रमाता इन्द्रिये इन्द्रियार्थसन्निकर्षे च करणे चरितार्थः भवति न तु फले प्रत्यक्षे। इन्द्रियं तत्सन्निकर्षादि तु प्रत्यक्षरूपफले चरितार्थं भवति। करणं तावत् फले चरितार्थं भवति। यथा परशुव्यापारः उद्यमननिपातनरूपः दारुद्वैधीभावे चरितार्थः। पुरुषस्य यागानुष्ठानजनितमपूर्वं स्वर्गे चरितार्थम्। पुरुषस्य इन्द्रियसन्निकर्षः प्रत्यक्षे चरितार्थः। करणस्य सिद्धासिद्धभेदेन वैविध्यं सोदाहरणं दर्शयत। करणं द्विविधं सिद्धम् असिद्धं चेति। सिद्धं करणं परश्वादि, असिद्धं उद्यमननिपातनलक्षणं यागः अपूर्वञ्च। एवमेव सिद्धं करणं इन्द्रियादि, असिद्धं इन्द्रियसन्निकर्षादि।